जय श्री कृष्ण। वसुदेव सुतं देवं कंस चानूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सतत युक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान उवाच मह्यं विश्व मनो ये मां नित्य युक्ता उपासते श्रद्धया पर्युपेतास्ते मे युक्ततमा मताः। ये त्वक्षर्म निर्देशम् अव्यक्तम् पर्युपासते सर्वत्र गम चिंत्यं च कूटस्थम् अचलं ध्रुवम्। संनियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोधिक्तरस्तेषाम् अव्यक्तम् सप्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यनेव योगेन माध्यायन्तोपासते तेषां समुद्धर्ता मृत्यु संसार सागरात् भवामि न चिरात् पार्थ मय्यावेशित चेतसाम्। मय्येव मन आधत्स्व मयि बुद्धिन्निवेशयः निवशिष्यसि मय्येव अथ उद्धर्व न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जयः। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भवः मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेकदप्त शप्तोऽसि कर्तुं मध्यगमाश्रितः। सर्वकर्मफलत्यागन् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यास ज्ञाना ध्यानम विशिष्यते ध्यानात् कर्म फल त्यागस त्याग शान्तिरनन्तरम्। अद्वेष्टा सर्वभूताना मैत्र करुण एव च निर्ममो निरहंकार समदुःख सुख शमी संतुष्टम सततम योगी यतात्मा दृढ़ निश्चयः। मय्यर्पित मनोबुद्धिर् यो मद्भक्तः समे प्रियः यस्मानो द्विजते लोको लोकानो द्विजते चयः। हर्षामर्ष भयोद्वेगर् मुक्तो यः सच मे प्रियः अनपेक्षा सुचिर्दक्ष उदासीनो गतव्यतः। सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रियः यो न दृश्यति न दृष्टि न सोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः समे प्रियः। समशत्रो च मित्रे च तथा मानापमानयो शीतोणु सुख दुःखेषु समसंगिर्न विवर्जितः। तुल्य निंदा स्तुतिर्मोनि संतुष्टं येन केनचित् अनिकेतस्थिर्मतिर् भक्तिमान्मे प्रियो नरः। ये तु धर्म्यामृतमृदं यथक्तुं पर्युपासते श्रद्धधाना मत्पर्मा भक्तास्ते तीव मे प्रियः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। योगेशं सचिदानन्दं वासुदेवं रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वंदे जगद्गुरुं। कृष्णं वंदे जगद्गुरुं।